प्रार्थनया वयं वर्गस्य आरम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। गाड़ी हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। सर्वेषाम् आगतानां स्वागतं करोमि। सम्प्रति कालिदासस्य रघुवंशमहाकाव्यस्य प्रथमसर्गस्य अध्ययनं प्रचलन् अस्ति। सुदक्षिणादिलीपयोः सन्ततिः नास्ति। तस्य कारणं ज्ञातुं तौ दम्पतिः वसिष्ठस्य आश्रमं गच्छतः। स्वस्य दुःखं विज्ञाप्य दिलीपः वदति, सन्ततेः आवश्यकता मम अस्ति मम कारणात् न, परन्तु मम पितरः कदाचित् सन्तृप्ताः न भवेयुः, प्रकामभुजः न भवेयुः, सम्यक् पातुमपि न शक्नुयुः इत्यनेन सन्ततेः आवश्यकता वर्तते। मम उपरि पितृऋणं भवति, अतः तस्य सन्तति यदि नास्ति चेत् अहं तस्य शोधनम् अपि न कर्तुं पारयामि इति दिलीपः वदति। एतस्य किमपि उपायं भवता क्रियमाणमस्ति इति सः वसिष्ठं वदति। यथा पूर्वस्मिन् काले ये रघुराजवः राजानः सन्ति, तेषां यत् किमपि दुष्करं कार्यं भवति, तेषां कार्याणां सिद्धिः अपि वसिष्ठस्य अधीनः भवन्ति इति अपि दिलीपः वदति। अनेन मम सन्ततेः स्तम्भनकारणं भवान् एव तत्र दूरीकरोतुं शक्नोति इति सः वदति। इदानीं यथा अस्माभिः पूर्वस्मिन् वर्गे दृष्टं, श्लोकत्रयम् अस्माभिः अधीतम्। इति विज्ञापितो राजा ध्यानस्तिमितलोचनः क्षणमात्रं वृषितस्थौ सुप्तमीन इव हृदः। इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं वृषितस्थौ सुप्तमीन इव हृदः। यदा दिलीपेन स्वस्य दुःखं विज्ञापितम् इति श्रुत्वा सः वसिष्ठः क्षणमात्रमेव समाधि अवस्थायां प्राप्तम्। कीदृशः नेत्रे सः निमील्य समाधिम् अवस्थायां गतः। तस्य बहु उत्तमा उपमा दीयते अत्र कविना। सुप्तमीन इव हृदः। यस्मिन् सरोवरे मीनाः अपि सुप्ताः भवन्ति, तादृशं शान्तः निश्चलीकृत्य नेत्रयोः चलनम् अपि निश्चलीकृत्य ध्यानावस्थायां समाधि अवस्थायां सः वसिष्ठः क्षणमात्रमेव गतवान्। अनन्तरं सः किं दृष्टवान् इति अपि वयं पश्यामः। सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथेनं प्रत्यबोधयत्।
सः भावितात्मा किं पश्यति? सः भावितात्मा अपश्यत्, प्रणिधानेन अपश्यत्, ध्यानावस्थायां समाधिना अपश्यत्। किम् अपश्यत्? स्तम्भकारणम्। यदा सन्ततिः न भवति, केन कारणेन न भवति इति सः अवगन्तुं शक्नोति। कस्य स्तम्भकारणं? सन्ततेः स्तम्भकारणं। पुनश्च कस्य सन्ततेः? भर्तुः। भर्तुः पतिः, अत्र भूमिपतिः, भुवो भर्तुः इति अत्र उल्लिखितमस्ति। भुवः इत्युक्ते भू इत्युक्ते पृथ्वी, भुवः पतिः इति भूपतिः। तस्य इति अस्मिन् सन्दर्भे दिलीपः। भुवोः भर्तुः सन्ततेः स्तम्भकारणं प्रणिधानेन सः भावितात्मा वसिष्ठः अपश्यत्। पुनश्च एनम् अकथयत्। एनम् इत्युक्ते दिलीपम् अकथयत्। इदानीं कारणं किम् इति सः वदति। एतावत्पर्यन्तम् अस्माभिः पूर्वस्मिन् वर्गे दृष्टवन्तः। इदानीं वयम् अग्रिमं श्लोकं पश्यामः। दृश्यते वा? दृश्यते। हाँ, वसिष्ठस्य राज्ञः सन्तानप्रतिबन्धकारणं कथनम् इत्यमाह। So Dilipa, the Vasishtha is telling the reason behind the stoppage of Santati or the Putram of to the Dilipa. Pura Shakramupasthaya Tavorvim Pratiyasyatah Asit Kalpataruchhayam Ashrita Surabhih Pathi. पुनः एकवारं वदामि। पुरा शक्रमुपस्थाय तवोर्विं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रितासुरभिः पथि। कोऽपि अनुवदतु। अहं वदामि। हाँ, विजया भगिनी वदतु। पुरा शक्रम उपस्थाय तवोर्वी प्रति यास्यतः असीत् कल्पतरुच्छायामाश्रितासुरभिः पतिः। पुरा शक्रम उपस्थाय तवोर्विं प्रति यास्यतः आसीत् कल्पतरुच्छायामाश्रितासुरभिः पथि। पुरा शक्रम उपस्थाय वदतु। आसीत् कल्पतरुच्छायामाश्रितासुरभिः पतिः। सुरभिः पथि। आशुतोष महोदय जी। पुरा शक्रमपुस्थाय पुनः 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 पुरा शक्रमपुस्थाय अपुस्थान शक्रम उपस्थाय पुरा शक्रमुपस्थाय पुरा शक्रमपुस्थाय अपुस्थाय नास्ति शक्रमुपस्थाय पुरा शक्रम उपस्थाय तवोर्वीं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रितासुरभिः पथिः। उत्तम उत्तम। सुब्बाराव महोदय। नमस्कार महोदय। नमस्ते, नमस्कार, स्वागतम्। पुरा शक्रम् उपस्थाय तवोर्वीं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रितासुरभिः पतिः। उत्तम उत्तम। मनोरमा भगिनी। पुरा शक्रमुपस्थाय तवोर्वीं प्रति यास्यतः आसीत् कल्पतरुच्छायामाश्रितासुरभिः पतिः। दत्त महोदय। म्यूट् अस्ति, भवान् अन्म्यूट् भवतु। पुरा शुक्रमुपस्थाय तवोर्वीं प्रति यास्यतः
आसीत् कल्पतरुच्छायाम् आश्रितासुरभिः पथि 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 कृष्णप्रिया भगिनी वक्तुम् इच्छति वा? धन्यवादः। नमस्कारः महोदय। नमस्कारः। पुरा शक्रमुपस्थाय तवोर्वीं प्रति यास्यतः आसीत् कल्पतरुच्छायामाश्रितासुरभिः पति। उत्तम उत्तम। इदानीं सः किं वदति? पूर्वस्मिन् काले कस्यस्मिन् काले? शक्रम् इत्युक्ते इन्द्रं संसेव्य संपूज्य यदा भवान् भूमिं प्रति प्रत्यागच्छत तस्मिन् समये तव यास्यतः या धातुः शत्रुप्रत्यय तस्य षष्ठी विभक्ति यास्यतः तव पथि इत्युक्ते मार्गे सुरभि आसीत् किम् आसीत्? कल्पतरु छायाम् आश्रिता इत्युक्ते उपविष्टा आसीत्। कल्पतरुः वृक्षस्य छायाम् उपविष्टा आसीत् इति एतस्य श्लोकस्य अर्थम्। पूर्वस्मिन् काले यदा भवान् स्वर्गलोकं प्रति गच्छति तस्मिन् काले यथा इति पूर्वस्मिन् काले यथा अस्माभिः पूर्वमपि दृष्टं रघुणां ये राजानः सन्ति तेषां मार्गाः अपि स्वर्गपर्यन्तम् आनाक रथवर्त्मना ते सर्वे सन्ति। सदेहं स्वर्गं प्रति गन्तुं ते प्रभवन्ति स्म। कदाचित् मनसि चिन्ता अपि भवेत् मृत्युलोकस्य प्राणी कथं स्वर्गं वा गन्तुं शक्नोति। परन्तु अयं तु त्रेतायुगस्य खलु। अनेन कदाचित् ते गन्तुं शक्नुयुः। वयं पूर्वमपि दृष्टम्। अतः स्वदेहे यदा किमपि साहाय्यं विदधातुम् इन्द्रस्य दिलीप गतवान् आसीत्। यदा सः पृथ्वीं प्रति आगच्छति स्म तस्मिन् समये तस्य पथि मार्गे कल्पतरुवृक्षस्य छायां सुरभि इति नाम्ना कामधेनु इति उपविष्टा आसीत्। एतदेव अस्य श्लोकस्य अर्थः। इदानीं पदच्छेदः कः करोति? सरलः श्लोकः अस्ति। अहं करोमि। हाँ, करोतु। पुरा शक्रम् उपस्थाय तव ऊर्वीं प्रति यास्यतः आसीत् कल्पतरुः छायाम् आश्रिता सुरभिः पथि। आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिः पथि। पुरा शक्रम् उपस्थाय तव उर्वीं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिः पथि। अत्र पश्यतु। इदानीं सन्धिः कः करोति? दीपक महोदय, सन्धि वदति वा? तवोर्वी गुणसन्धि य आस्यतः सवर्ण दीर्घ सन्धि। कुत्र सवर्ण दीर्घ सन्धि? यास्यतः न, नहीं, तत्र कुत्रापि सन्धि नास्ति। तरुः छायाम् आश्रिता। वदतु। विसर्गस्य श्रुत्वम् अस्तु। न, विसर्गस्य श्रुत्वम् आदौ एका सन्धि अस्ति। आश्रिताः न, आश्रिताः कथं भवति? बहवः धेनवः नास्ति खलु, एक एव धेनुः अस्ति। कल्पतरु अधिकं छाया, अनयोः मध्ये एकः सन्धिः अस्ति। कल्पतरु अधिकं छाया।
कः सन्धिः स श्रुत्वं न तत् च्युतं कदा आगच्छति अत्र कथं भवति च्युत्वं कथं भवति वदतु भवान् वदतु सकारादेश तदनन्तरं श्रुत्वं सन्धि न सकार कथम् आगच्छति वदतु सकार यदा भवति तकार भवति तदा हि सकार भवति अत्र तो छकार अस्ति छाया कल्पतरु अधिकं छाया एतस्मिन् तकारः न विद्यते अनेन सकारस्य आगमः न भवति इति तुगागम सन्धिः अस्ति अत्र का सन्धि तुगागम तकारस्य आगम भवति अनन्तरं श्चुत्व भवति अस्तु कल्पतरु अधिकं छाया यदि यदा कल्पतरुः यदि पूर्वम् उकारः अस्ति ह्रस्व स्वरः अस्ति अनन्तरं छकारः अस्ति अनयोः मध्ये तकारस्य आगमः भवति अनन्तरं श्चुत्वं भूत्वा तस्य चकारः भवति यदा परशु छिन्नः परशु च छिन्नः इति भवति ह्रस्व परशु छिन्नः परशु इति ह्रस्व उकार अनन्तरं छकार छिन्नः अनयोः मध्ये चकार तकारस्य आगमः भवति अनन्तरं तकारस्य श्चुत्वं भूत्वा चकारः भवति अवगन्तुं शक्यते वा सर्वे किञ्चित् तुगागम सन्धि विषये अपि कुत्र आगच्छति एतदेव मया उक्तं खलु यदा पूर्वस्मिन् ह्रस्व कोऽपि स्वरः अस्ति ह्रस्वस्वरः स्यात् अत्र पश्यतु कल्पतरु इति ह्रस्व उकारः अस्ति अनन्तरं छकार अस्ति छकार अस्ति अनयोः मध्ये तकारस्य आगमः भवति so there has to be a hrasva swara before and then a chakara in between there is an agama of takara tugam sandhi tugagam and when the takara after the shchutvam sandhi it will convert to chakara okay just like we have parshut chinna so cut by parshu ह्रस्व उकार अधिकं छिन्नः एनयोः मध्ये चकार आगच्छति परशु छिन्नः तत्र दीर्घप्राण एव न दीर्घ न भवति परशु छिन्नः मम प्रश्न महाप्राण वा अल्पप्राण द्वयोः मध्ये भवति वा महाप्राण कुत्र महाप्राण भवेत् छकारः न चकारयोः अधिश्च अस्ति तर्हि न भवति छकार अस्ति चेदेव भवति छकार केवलं छकार केवलं छकार that's why I'm telling छकार is it second cha not the first one तदेव मम प्रश्नः महोदय धन्यवादः यदा छकारः अस्ति तस्मात् पूर्वं तकारस्य आगमः भवति अनन्तरं श्चुत्वे कृते तस्य तकारस्य चकारः भवति आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिः पथि महोदय पदच्छेद itself is a tugagama exactly पदच्छेद is a tugagam sandhi धन्यवादः सुरभिः अनेगम पथि महोदय तत्र तु ऊकार नास्ति पदच्छेद कोऽपि ह्रस्वस्वर भवेत् कोऽपि ह्रस्वस्वर भवेत् धन्यवादः अत्र सुरभिः अधिकं पथि दीपक महोदय कः सन्धिः अत्र सुरभिः सॉरी उपपद्मानीयः
पुरा शक्रम उपस्थाय तवोर्विं प्रति आस्यतः आसीत् कल्पतरुच्छायामाश्रितासुरभिः पथि। अत्र पश्यतु, तव अधिकम् उर्विं गुणसन्धि, कल्पतरु अधिकं छायां, तुगागम अधिकं श्चुत्वम्, आश्रिताः अधिकं सुरभि विसर्गस्य लोपः। अत्र क्षम्यताम्, अत्रापि मया दोषः कृतः। तव अधिकम् उर्विं गुणसन्धिः, कल्पतरु अधिकं छायां, तुगागम अधिकं श्चुत्वम्। अत्र लेखितुं वयं शक्नुमः। तदा मार्गे हम्म टाइपो एरर। पश्यतु, कदाचित् पुरा भवान् इन्द्रदेवं पूजयित्वा भूलोकं प्रति प्रत्यागच्छन् आसीत्। तदा मार्गे कल्पवृक्षस्य अधः छायायां सुरभिः नाम कामधेनुः स्थिता आसीत्, उपविष्टा आसीत्। भावार्थः पश्यामः। वसिष्ठः ध्यानेन दिलीपस्य सन्तानाभावस्य कारणं ज्ञात्वा दिलीपाय अवोचत्, पूर्वं कदाचित् त्वम् इन्द्रं संसेव्य भुवमुद्दिश्य यदा आगच्छन् आसीः, तदा मार्गे कल्पवृक्षस्य अधः छायायां कामधेनुः स्थिता आसीत् इति। He is just informing him that when you were returning from Swargaloka, when you were coming back, in your way, Surabhi Nama Kamadhenu was sitting underneath the Kalpavruksha tree. Just like on a former occasion, when you were returning to the earth, having worshipped Indra, Samsevya, Sampujya, Surabhi, the divine cow, was reposing under the shade of a kalpa or desire-granting tree on your way. Pathi का शब्दः कोऽपि वक्तुं शक्नोति वा? पथि अत्र दृष्टं। पथिन् पथिन् इति प्रातिपद शत्रु प्रत्यय सप्तमी विभक्ति न, पथिन् पथिन् इति प्रातिपदिक। रोड न, रास्ता। on the road, on the road, on the road. पंथाः पंथानौ पंथानः इति प्रथमा विभक्तौ। पथि इति सप्तमी अस्ति, परन्तु प्रथमा विभक्तौ पंथाः पंथानौ पंथानः मार्गः। सो पथि सप्तमी अस्ति चेत् मार्गे। अन्वयार्थं पश्यामः। पुरा इत्युक्ते पूर्वस्मिन् काले शक्रम् इन्द्रम् उपस्थाय संसेव्य संपूज्य ऊर्वीं पृथिवीं भुवं प्रति उद्दिश्य यास्यतः गमिष्यतः तव दिलीपस्य पथि मार्गे कल्पतरुच्छायां कल्पवृक्षस्य छायाम् आश्रिता उपविष्टा सुरभिः कामधेनुः आसीत् अभूत्। इदानीं वाक्यविश्लेषणं कुर्मः। क्रियापदमस्ति आसीत्। प्रथमा विभक्तौ पदानि सन्ति सुरभिः आश्रिता, द्वितीया शक्रं पूर्वीं कल्पतरुच्छायां, षष्ठी तव यास्यतः, सप्तमी पथि अव्ययानि उपस्थाय पूर्वा प्रति।
एतस्मिन् सन्देहः अस्ति वा? तर्हि पश्यामः आकाङ्क्षा कथं भवति। आसीत् इति आकाङ्क्षा प्रक्रियापदं वयं स्वीकुर्मः। का आसीत् इति सुरभिः। कीदृशी सुरभिः? आश्रिता, उपस्थिता, उपविष्टा। काम् आश्रिता? कल्पतरुच्छायाम् आश्रिता। कुत्र आश्रिता? पथि। कस्य पथि? तव, दिलीपस्य। कीदृशस्य तव? यास्यतः। He was going. कां प्रति यास्यतः? पूर्वीं प्रति यास्यतः। तव। किं कृत्वा यास्यतः? उपस्थाय। कम् उपस्थाय? शक्रम्। कदा? पुरा। पुरा काले शक्रम् उपस्थाय पूर्वीं प्रति यास्यतः तव पथि कल्पतरुच्छायाम् आश्रिता सुरभिः आसीत्. If you just take from backwards, you will get the complete अन्वय. पुरा शक्रम् उपस्थाय पूर्वीं प्रति यास्यतः तव पथि कल्पतरुच्छायाम् आश्रिता सुरभिः आसीत्. व्याकरणंशः पश्यामः. पुरा इति अव्ययम्. शक्रम्. शक्रम् इत्युक्ते इन्द्रः. द्वितीया विभक्तौ अकारान्त पुल्लिंग शक्र इति शब्दः. द्वितीया विभक्ति एकवचनम्. उपस्थाय. कोऽपि वदतु. उपस्थाय. अनम्यूट अस्ति, भवान् वदतु. म्यूट करोतु. उप अधिकम स्था धातु ल्यप् प्रत्यय शत्रु षष्ठी विभक्ति. अत्र विभक्ति न भवति. यदा ल्यप् प्रत्यय भवति चेत् अव्ययं भवति. यदा ल्यप् त्वा तुमुन् प्रत्ययौ प्रत्ययाः सन्ति चेत् तस्य विभक्तिरूपं न भवति. अत्र उपस्थाय इति लबन्तपदम् अनेन अव्ययं भवति. तव सरलः अस्ति. तकारान्त युष्मत् शब्द सर्वनाम त्रिषु लिंगेषु समान शब्दः. षष्ठी एकवचनम्. पूर्वीं. पूर्वी इति इकारान्त शब्दः. दीर्घ इकारान्त. स्त्रीलिंग शब्द. द्वितीया एकवचनम्. प्रति अव्ययम्. यास्यतः. कोऽपि अस्य अन्वेषणं कर्तुं शक्यते वा? अस्माभिः चर्चितम् अयं पदम्, इदं पदम्. इदानीं भवान् उक्तवन्तः या धातु षष्ठी विभक्ति. तस्य प्रातिपदिकं किं? यास्यतुः सप्तमी षष्ठी आगच्छति. चत्रन्तरूपा. या धातु अस्ति शत्रु प्रत्यय अस्ति तर्हि यातृ भवति वा? यातृ भवति. यान् प्रथमा विभक्तौ यास्यन् इति पुल्लिङ्ग शब्दः भवति. परन्तु स्य कुतः आगच्छति? यास्यानौ यास्यानः वा? भवान् यास्यत् इति प्रातिपदिकं भवति. अत्र शत्रुप्रत्ययस्य प्रयोगः अस्ति, परन्तु अत्र स्य शत्रुप्रत्ययस्य प्रयोगः अस्ति. भविष्यत्काले स्य शत्रुप्रत्ययः युज्यते. स्य शत्रु गमिष्यति इति अर्थेन. ओके ओके. सो स्य शत्रु. तो यास्यतः अर्थं भविष्यत् रूपम् अस्ति वा? हाँ, भविष्यति, गमिष्यति इति अर्थम. जब आप जा रहे होंगे इन दैट सेंस. ओके ओके या. सो यास्यत, यास्यत्, यास्यत् इति प्रातिपदिकं या धातोः स्य अधिकं शत्रु प्रत्यय. यास्यत् इति प्रातिपदिकं भवति. तस्य षष्ठी विभक्ति. यास्यतः तव, दिलीपस्य विशेषण.
या प्रापणे इति धातोः स्य शत्रुप्रत्ययः लट् लकारे याति इति भवति रूपं, लृट् लकारे यास्यति भवति प्रथम पुरुष एकवचने, तकारांत पुल्लिंग यास्यत् शब्दः षष्ठी विभक्ति एकवचन, यास्यत् शब्दः षष्ठी एकवचन, तकारांत शत्रुप्रत्ययान्त शब्दः। किन्तु तत्र तु लङ् लकारे पूर्वमेव अभवत् तद् घटना। हाँ, परंतु घटना भविष्यत्काले कथम् आगच्छति? भविष्यत्काले सः एवम् इमं पश्यति यत् पूर्वस्मिन् काले आगमिष्यन्ति इति अर्थे तद् प्रति गच्छति। मम मनसि अपि एतदेव प्रश्नः उदभवत् यत् केन अर्थेन यास्यतः भविष्यत्कालस्य प्रयोगः क्रियते अस्मिन्, परन्तु स्य शत्रुप्रत्ययः एतस्मिन् सन्दर्भे अपि प्रयोक्तुं शक्यते। वयं यत् पूर्वस्मिन् काले यत् किमपि भवति अनन्तरं तस्य किञ्चित् भविष्यत्कालं क्रियायाः भविष्यत्कालं ज्ञापयितुं वयं कर्तुं शक्नुमः इति मम विचारः। धन्यवादः। अत्र यथा एकम् उदाहरणं यदा पश्यामि, पचति इति क्रियापदमस्ति, बालकः पचति, माता पश्यति। पचति इति तस्य लृट् लकाररूपं कथं भवति? पक्षति। तस्य तर्हि पक्षतः बालकं माता पश्यति। So the mother is seeing the boy who will be cooking in that sense. अथवा जनकः Whatever. I am just giving an example. आम्। सुबा महोदय, प्रश्नः अस्ति वा? हस्तम् उन्नीतवान्? अन्म्यूट् भूत्वा वदतु, अन्म्यूट् भवतु। No sir, no question sir. Course. I don't know how it was happening. Okay, sorry. Okay, doesn't matter. आसीत् अस् भुवि इति धातोः लङ्घि प्रथम पुरुष एक वचनम परस्मैपदी रूपम। कल्पतरुच्छायां, कल्पतरोः छाया इति ताम् इति षष्ठी तत्पुरुष समासः। कल्पतरोः छाया षष्ठी तत्पुरुषम्। किम्? कल्पतरोः छाया ताम् आकारान्त स्त्रीलिंग शब्द द्वितीया विभक्तौ एकवचन। कल्पतरु छाया इति प्रातिपदिकं भवति, तस्य द्वितीया विभक्तौ रूपं भवति। आश्रिता आकारान्त स्त्री प्रथमा एकवचनम्। आङ् इति उपसर्गेण सह श्री इति धातोः कतः प्रत्ययः। आश्रिता। So whenever you see just we are using a kata pratyaya, by default it means that it has been added a sthir pratyaya. Okay. So when using a kata pratyaya, we automatically don't get the rupam like ashrita, ashrita, ashritam. When we are using a kata, so what we have a kata in hand, when after doing the it sangya, we'll just have a ta pratyaya, ta. Only ta is left. So a, shri and ta it should be. How does a comes? So here the stri pratyaya is added, either chap or tap. Okay. There are three pratyaya, chap, tap and tap, which are added depending on the circumstances to make an akaranta padam. So it doesn't automatically becomes a ta pratyaya, or does not automatically becomes ashritaha, ashrita, ashritam. We have to use that pratyaya. Similarly, the striling shabda ending with e, we have a nip and ish pratyaya, which are added to a pulling shabda to get it, make it a striling shabda.
अस्तु आश्रिता सुरभिः कारांत स्त्री प्रथमा एकवचनम पथि इति नकारांत पुल्लिंग पथिन शब्दः सप्तमी विभक्ति एकवचनम प्रथमा विभक्तौ पंथाः पंथानौ पंथानः इति रूपाणि सिद्ध्यन्ति। अस्तु एतस्मिन् कोऽपि सन्देहः अस्ति वा? अवगम्यते खलु? महोदय। आम्। कोऽपि अनुवक्तुम् इच्छति वा श्लोकं येन एतावत्पर्यन्त न उक्तम्? पुरा शक्रमुपस्थाय तवोर्विं प्रति यास्यतः आसीत् कल्पतरुच्छायामाश्रिता सुरभिः पथि। सुरभिः पथि, not pathi. Sometimes I also do make errors at the end. पुरा शक्रमुपस्थाय तवोर्विं प्रति यास्यतः आसीत् कल्पतरुच्छायामाश्रिता सुरभिः पथि. So this is पति इत्युक्ते महोदय पति पथि मार्गे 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 पन्थानं पन्थाः ओके महोदय तत्र पादान्ते अस्ति चतुर्थपादान्ते इत्युक्ते दीर्घः उच्चारणं न भवति वा? न अत्र न भवति। यदा कथं भवेत् यदा शब्दः एव पदमेव अस्ति तर्हि कथम् अहं मनसि तो न कर्तुं शक्नोमि। यदा राम इति पद वाक्यस्य अन्ते भवति अहं रामा वदामि वा? न वक्तुं शक्नोमि। राम एव वक्तव्यं मया। किन्तु छन्दस् मध्ये तत्र चतुर्थपादे पादान्ते यदि ह्रस्वः भवति चेत् तदपि दीर्घ एव उच्चारणीयम् इति कुत्रापि कदाचित् अहं न जानामि, परन्तु अस्मिन् श्लोके यदा मया दृष्टं ह्रस्वस्वरः अस्ति चेत् इकार ह्रस्व एव वक्तव्यं भवति। तदेव संशयः एव न कदाचित् स्यात् छन्दसि बहवः नियमाः सन्ति। अनेन अन्तिम शब्दः यदा भवन्तः सर्वे छन्दसां विषये पठितवन्तः तर्हि जानीयुः अन्तिम पदस्य अन्तिम वर्णस्य यदा लघु गुरु क्रियते चेत् अन्तिम पदस्य विवर्णनं न करणीयम्, त्यक्तव्यमेव। धन्यवादः महोदय। मम समीपे प्रवेशस्य पुस्तकम् अस्ति। तत्र नकारान्त पुल्लिङ्ग गुणिन् शब्दस्य टेबल् अस्ति। पति पथिन् इति भिन्नः शब्दः अस्ति, तस्य विभक्तिरूपाणि अपि भिन्नानि भवन्ति। गुणि गुणिनौ गुणिनः, परन्तु पन्थाः पन्थानौ पन्थानः। अत्र एतत् पति समानं नास्ति किल? नास्ति। पथिन् इति रूपं भवति। बहूनि रूपाणि सन्ति न? नकारान्तः बहूनि रूपाणि सन्ति। नकारस्य प्रायशः 4 रूपाणि अन्य शब्दानि सन्ति। यदा राजन् इति शब्दः अस्ति तर्हि राजा राजानौ राजानः वयं वदामः खलु। अष्टाध्यायीम् ऐप् मध्ये अहं पश्यामि। धन्यवादः। दृष्ट्वा अस्मभ्यमपि बोधयतु कथम् आगच्छति। महोदय प्रयत्नं करोमि अवश्यम्। अस्तु तर्हि अनन्तरं श्लोकं पश्यामः। एतस्मिन् कोऽपि शङ्कः सन्देहः नास्ति खलु? तर्हि अग्रे गच्छामः। इदानीं 670 श्लोकः। कामधेनोः प्रदक्षिणाकरणे हेतु प्रदर्शयति इति। यदा कामधेनु तत्र स्थिता आसीत् सा पूजा क्रिया अर्हा इति वक्तुं शक्नुमः। कामधेनु अस्ति,
अनेन तस्याः प्रदक्षिणा करणीया इति दिलीपेन न कृतम्। अनेन तस्य सा शापं ददाति। धर्मलोपभयाद्राग्निं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। धर्मलोपभयाद्राग्निं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। पुनः कुत्रापि अनुस्मरणपि भवति, कुत्रापि इमां स्मरणपि भवति। पाठभेदः स्यात् कदाचित्। यया मया अनयोः अपि उल्लिखितम् अत्र। धर्मलोपभयाद्राग्निं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। So kriyaharyam, when I take a yati of kriyaharyam, so I say makara. If I don't take a yati, pradakshina kriyarhayan tasyan tvam sadhunacharaha. Avagatam? Idanim vadatu. Anuvadatu. Ko vadati va? Ka vadati va? Unmute bhutva vadatu. प्रयत्नं करोमि महोदय। हाँ, करोतु कृष्णप्रिया भगिनी। धर्मलोपभयाद्राग्निं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। मया किम् उक्तम् आसीत्? प्रदक्षिणक्रियार्यः प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। तकार अस्ति खलु? तकारस्य तवर्गस्य अन्तिम वर्णः। प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। उत्तमम्। So when you take this, why I am insisting on uchcharan of the fifth varna? Because when our jivva is moving from one varna to another, it will be easier for you to shift to that particular varga. If you are telling set makara, tasyam, and again there you are doing takara, right, which is a talavya. So just before that, we are using a takara, talavya, and nakara is a talavya sthan. So anuswarasya nakara uchcharana bhavet. So it will be easier to shift from one sthana to another sthana easily. So we are basically staying in the same sthana from the previous varna, right? Anuswara, asya makarasya anuswara bhavati. Anuswarasya panchama varna anena tadrasham uchcharanam bhavet. इदा तस्य वर्गीय व्यञ्जनाः सन्ति। अनुस्वारस्य अनन्तरं वर्गीय व्यञ्जनाः भवन्ति। तदा तत्तत् वर्गस्य पञ्चमवर्णस्य उच्चारणं भवेत्। इदानीं वदतु कोऽपि। सत्या भगिनी। नमो नमः महोदय। नमो नमः। धर्मलोपभयाद्राज्ञीं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। उत्तमम्। धन्यवादः। अहं वदामि महोदय। हाँ, सुब्बाराव महोदय। धर्मलोपभयद्राज्ञीं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। Here you take a stop at Pradakshina Kriyarhayam. So you can use makara instead of nakara. So if you wouldn't have taken a stop yati, so आपको continuous nakar बोलना चाहिए. Pradakshina Kriyarhayam. So when I say Kriyarhayam, so there is an anuswarasya makara uchcharanam bhavati.
So when I say pradakshina kriyaharhayan tasyan tvam sadhuna charaha, so I am continuously ucharanam, continually chanting the shloka. So in that case, it will be easier for us if you shift to the panchama varna ucharanam. Okay. Okay. Pradakshina kriyarhayam. Kriyaharyan Tasyan tasyan tvam sadhuna charaha. अन्य कोऽपि वक्तुम् इच्छति वा? आमां वदामि वदामि दक्षा भगिनी। धर्मलोपभयाद्राग्नीं ऋतुस्नातामिमां स्मरन् प्रदक्षिणा क्रियार्यार्यां तस्यान्तं साधुनाचरः। धर्मलोप भयाद्राग्नीं ऋतुस्नाताम् इमां स्मरन् प्रदक्षिण क्रियार्हायान् तस्यान् त्वं साधुनाचरः। धर्मलोपभयाद्राग्नीं स्नाति स्नानं करोति। अच्छा, स्ना अस्ति। स्ना ऋतुस्नातामिमां स्मरन् प्रदक्षिणा क्रियाहार्यान् क्रियाहार्यां तस्यान्तं साधुनाचरः। भवानी महोदय वदतु। आं महोदय वदामि वा? एकनिमिषं भगिनि। भवानी महोदय वदतु। धर्मलोपभयाद्रागीं ऋतुस्नातामिमां स्मरन् प्रदक्षिणा क्रियार्हार्यां तस्यां त्वं साधुनाचरः। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति? लक्ष्मी भगिनी वा? महोदय नमस्कारः। नमस्कारः। कृपया वीडियो उद्घाटयतु। धर्मलोपभयाद्रागीं ऋतस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। समानमेव भवती न उक्तवती स्यात् कदाचित्। When you are taking a yati or stopping somewhere in between the shloka and there is a anuswara, atra pashyatu pradakshina kriyarharyam. When you are taking a stop after kriyarharyam, then anuswarasya makara uchcharanam bhave. But if you are not taking a yati, you are doing a continuous uchcharanam, so kriyarharyam tasyan tvam sadhunacharaha. तत् तकारस्य अन्तिमवर्णस्य उच्चारणं भवेत्। अस्तु। मनसि सर्वदा निधाय इति उच्चारणं करणीयम्। अन्य कोऽपि वक्तुम् इच्छति वा? अहं वदामि महोदय। वदतु आशुतोष महोदय। धर्मलोपभयाद्राग्नीं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। उत्तमम् अशोक महोदय। अस्तु। अत्र अस्मिन् श्लोके सः किं वदति? वसिष्ठः दिलीपं वदति, यदा त्वं प्रत्यागच्छति स्म तस्मिन् समये त्वम् इमां राज्ञीं चिन्तनं करोषि मनसि। राज्ञी सुदक्षिणा समीपे एव स्थिता आसीत् खलु, दिलीपस्य समीपे एव आसीत्। अतः इमां राज्ञीं त्वं चिन्तनं करोषि इति सः दिलीपः वदति। तस्मिन् काले सः ऋतुस्नाता, भवती सर्वे जानन्ति ऋतु, what I say, periods. After 4 days, you get, after the completion of 4 days, you take a bath to get the pavitra. And as per our
dharmashastram, it is necessary for a husband to be with her. So now what he says is, constantly he was thinking, Dilipa was thinking that now that she is a Rutusnata, I have to be with her. And he is on the way. That how fast can I reach? So he did not see the sitting Surabhi. It was not intentional that he did not do anything, but he was in his own thoughts about the Ragini, because if I am not there, I will be having some dharma lopa, because yatha dharme uktam maya taya sah sthitavyam आसीत्, परंतु यदा हम न गंतुम शक्नोमि तया सह तर्हि मम धर्मलोपस्य किंचित भय भवति इति अस्मिन् श्लोके वसिष्ठः वदति। तव किं दोषः भवता कृता इति, भवतः दोषः किम्? यदा इति सुरभि स्थिता आसीत्, त्वं गत्वा प्रदक्षिणां पूजाम् इति यदा त्वया कृता कर्तव्या आसीत्, परन्तु त्वया न कृता इति एव तस्य अर्थः अत्र अस्मिन् श्लोके। तर्हि अत्र पश्यन्तु, इदानीं पदच्छेदः कोऽपि वदतु। अहं वदामि महोदय। हाँ, मनोरमा भगिनी। धर्मलोपभयात् राज्ञीं ऋतुस्नाताम् इमां स्मरन् प्रदक्षिणक्रिया अर्हायां तस्यां त्वं साधु न आचरः। उत्तमम्। सन्धि विषये वदति वा? आम्, भयाद् प्लस् राज्ञीं जस्त्वं ऋतुस्नानाम् इमां स्मरन् प्रदक्षिणा क्रिया अर्ह्यां सवर्णदीर्घ क्रिया अर्हायां सवर्णदीर्घ न आचरः अपि सवर्णदीर्घ। उत्तमम्। धर्मलोप भयाद अधिकम राज्ञीं चष्टु संधि प्रदक्षिण क्रिया अधिकम अर्हायां सवर्ण दीर्घ संधि नाचर इति मया न लिखितम्, अहमपि लिखामि अत्र। न आचर इति अपि सवर्ण दीर्घ संधि अस्ति न? न आचरणः लिखामि तदेव लिखामि। अत्र ऋतुगमनस्य अभावात् धर्मनाशः मा भूत् इति धिया सुदक्षिणाम् एव भवान् चिन्तयति स्म। मार्गे स्थितामपि कामधेनुं भवान् न लक्षितवान्, तस्याः सम्माननं न कृतवान्। स्वर्गलोकात् आगमन समये दिलीपः धर्मपालस्य भंगभीत्या ऋतुस्नातायाः सुदक्षिणायाः चिन्तने आसन्। राज्ञ्याः ऋतुकाले अभिगमनस्य सहवासस्य अभावेन राजा दिलीपः धर्मलोपस्य भयम् आप्तवान्। केवलं सुदक्षिणायाः एव चिन्तनं कुर्वन् आसीत्। अतः एव तत्र स्थितां कामधेनुम् अनवधानात् न अवलोकितवान्। सः अज्ञानवश एव अलक्षितं कृतवान्, अवलोकितं न कृतवान्। सा सुरभिः तु प्रदक्षिणादि संस्कारेण सत्कारयोग्या, परन्तु दिलीपेन तस्याः सम्माननं न कृतम्। तस्याः धेनोः उपेक्षा असाधु इति वसिष्ठमहर्षिः दिलीपमहाराजं उक्तवान्। यदा यदा मार्गे गच्छन्तः यदा गोः वा धेनुः आगच्छति तस्य प्रदक्षिणा करणीया इति अस्माकं धर्मशास्त्रेषु उक्तमस्ति। यदा मार्गे यदा ब्राह्मणः भवति वा मन्दिरम् आगच्छति वा तत्र गत्वा
प्रदक्षिणा तथा पूजा करणीया इति उक्तमस्ति धर्मशास्त्रेषु, परन्तु त्वया एतत् न कृतम्, अनेन तव दोषः अभूत् इति वसिष्ठः वदति दिलीपम्. Full of thoughts of this, your queen, Imam Ragnim. So Ragni, the queen, was sitting just beside him. So Imam Ragnim, bathed after menstruation, being afraid to violate a sacred obligation to her, you did not act properly towards her. Kamdhenu, who deserved the honor of circumambulation, Pradakshina. अवगम्यते वा? सन्देहः अस्ति? अस्तु, अन्वयार्थं पश्यामः. ऋतुस्नातां, कृतस्नातां, so रजसः कारणेन स्नातां. So after the period, when it is over, the taking bath to get purified. आर्तव समयानन्तरं कृतं स्नानम् इति ऋतुस्नानम् इति कथ्यते. इमाम् एतां राज्ञीं महिषीं सुदक्षिणां धर्मलोपभयात्, धर्मपालनस्य भङ्गभीत्या, धर्मभ्रंशस्य भीतेः, स्मरन् अनुध्यायन् प्रदक्षिणक्रियार्हायां परिभ्रमणक्रियायोग्यां तस्यां कामधेन्वां सुरभ्यां त्वं दिलीपः साधु उचितम् अत्र प्रदक्षिणाद्युचितं सत्कारं, प्रॉपर समथिंग, न आचरः, आचरण न कृतवान्. अस्तु, अस्मिन् सन्देहः अस्ति वा? अस्तु, अग्रे गच्छामः. वाक्यविश्लेषणं विभक्तिश्च पश्यामः. क्रियापदम् आचरः, यत्र प्रतिषेधम् अस्ति चेत् नकारः एतस्मिन् एव भवति. यदा वयम् अन्वयं कुर्मः, प्रथमा विभक्तौ त्वं स्मरन्, द्वितीया ऋतुस्नाताम् इमां, राज्ञीं साधु, पंचमी धर्मलोप भयात्, सप्तमी तस्यां प्रदक्षिण क्रियार्हायाम्, अव्ययं न. साधु अव्ययं नास्ति वा? साधु द्वितीया विभक्तौ भवति, अव्ययमपि भवितुम् अर्हति. अत्र क्रियाविशेषणत्वेन अत्र प्रयोगः अस्ति. ओके. अत्र पश्यतु, आकांक्षाक्रमः. कथं न आचरः, कः न आचरः, कः त्वं दिलीपः न आचरः, कथं न आचरः. सो न आचरः इज अ क्रिया विशेषण बेसिकली. So you can use it. Kriya visheshanams are always dvitiya, right? हाँ. So त्वं दिलीपः, अत्र कथं न आचरः, साधु न आचरः. कस्यां साधु न आचरः, तस्यां, तस्यां कामधेन्वां, कीदृश्यां तस्यां, प्रदक्षिण क्रियार्हायां, धेनोः धेन्वाम् इत्युक्ते. किं कुर्वन् न आचरः, स्मरन्, कां स्मरन्, इमां, काम् इमां राज्ञीं, कीदृशीं राज्ञीं, ऋतुस्नातां. किमर्थं स्मरन्, धर्मलोपभयात्. So my dharma lopa will be happening if I am not near her when she needs me. He was constantly thinking about that when he was coming towards the earth from Swargaloka, and accordingly he could not see the Surabhi Kamadhenu who was sitting under the Kalpataru tree. So by knowingly or unknowingly he committed an error or a dosha or a papa. Sometimes we commit papam, doshaha vayam kurmaha. Yada vayam chalamaha tari asmakam padam pipilikaha gachanti
तस्याम् उपरिमपि भवति, यदा अज्ञानवश भवति तस्य पापमपि भवति, जानन् अपि वयं कुर्मः तस्यापि पापं भवति एव। परन्तु वसिष्ठः वदति दिलीपः, ज्ञात्वा इति त्वया न कृतम् अयं पापं, परन्तु तव मनसि अन्यत् विचारं चलन् अस्ति। So he says why he thinks that Dileepa is not like any other one, then he is constantly thinking about the thought process like any other thing. But whatever he was thinking has to be confirming, because as we had learned previously, he was always, his thoughts and everything was confined in between the dharma. All the shastra anusarena tasya chalanam bhavati. So he was always thinking how I can be abound within the rules laid down by my dharma. So if my wife needs me after 4th day, so I should be there with her. And because the Nandini will give the shapa that because you are thinking of the sahvasa I have to use the word intercourse with your wife to get a progeny, to the son. So yavat paryantam tvam mama santatehe pujam na karoshi tavat paryantam tava api praja na bhavati iti sa shashapa vayam agrime shloke pashyamah. You were constantly thinking about your progeny that will going to happen, but I curse you that till the time you give the prostrate to my santati, do the puja to my santati, you will not get a santati at all. व्याकरणनुसारं पश्यामः। अन्वयः अस्माभिः दृष्टः। ऋतुस्नाताम् इमां राज्ञीं धर्मलोपभयात् स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वम् इति प्रदक्षिणाक्रियारूपम् उचितं विधिं साधु न आचरः। साधु इत्युक्ते proper something, what is to be done he did not do. Okay, so now व्याकरणंशाः समासश्च पश्यामः। धर्म लोप भयात्, धर्मस्य लोपः धर्मलोपः, धर्मलोपात् भयं धर्मलोप भय तस्मात्, पंचमी विभक्ति. Can you say why dharmalopasya bhayam or dharmalopat bhayam? Can anyone say why I have written this? Anyone? He तत्र पंचमी विभक्ति एव आगच्छति. हाँ, भय भीति अस्ति चेत् तत्र सर्वत्र पंचमा पंचमी विभक्ति एव भवितव्यम्. So whenever you see, although the meaning conveyed is धर्मस्य लोप, परंतु अत्र पंचमी आवश्यकी. धर्म लोप भय तस्मात्, पंचमी विभक्ति. तब पंचमी तत्पुरुष समास भवति. अत्र उकारान्त नपुंसकलिंग. व्याघ्रात् भयं चोरात् भयं, हाँ, व्याघ्रात् भयं चोरात् भयं चोर भयं तादृशमेव. कारान्त नपुंसकलिंग पंचमी विभक्ति एकवचनम्. धर्मलोप भयात्. राज्ञी ईकारान्त राज्ञी शब्दः द्वितीया विभक्तौ एकवचनम्. ऋतुस्नातां ऋतुना स्नाता तां, तृतीया तत्पुरुष समासः. ऋतुना स्नाता तां, तृतीया तत्पुरुषः. आकारान्त स्त्रीलिंग शब्द द्वितीया विभक्तौ एकवचनम्. ऋतुस्नाता इति प्रातिपदिकं भवति. इमां दकारान्त इदं शब्द सर्वनाम शब्द भवति. स्त्रीलिंग शब्द द्वितीया विभक्तौ एकवचन रूपम्. स्मरन्, कोऽपि वदतु. स्मरन्, येन द्रष्टः स न वदतु. स्मरति, स्मर शब्दः
तस्य शत्र एक प्रथमा एक शत्रन्त एकवचनं हाँ, धातु का भवति मृ एक निमिषं भगिनी, एक निमिषं भवानी महोदय प्रयत्नं करोति। हाँ, स्मृ इति धातोः, स्मृ इति धातोः, स्मर वा स्मर न स्मृ धातोः, धातु एक्चुअली इज ए स्मृ। when you are doing shatru pratyay or when you are adding when you are making a word or padam out of it, it will get a gunadesha. So smro will become smara, smarati. So we are using a shatra pratyay here. So also it happens that it is a sarvadhatuk pratyaya. So smarat. Smarat iti takaranta प्रातिपदिकं भवति, तस्य पुल्लिंग शब्दस्य प्रथमा विभक्तौ स्मरन्, स्मरन्, स्मरन्तौ, स्मरन्तः। तकारान्त स्मरत् शब्दः पुल्लिंग प्रथमा एकवचनं, स्मृ धातुः शत्रुप्रत्ययः। प्रदक्षिण क्रियार्हायां, प्रदक्षिणस्य क्रिया, प्रदक्षिण क्रिया षष्ठी तत्पुरुष समासः। प्रदक्षिण क्रिया अर्हति इति अर्हा, प्रदक्षिणा क्रियार्हा। प्रदक्षिण क्रियायाम् अर्हा इति प्रदक्षिण क्रियार्हा तस्याम्. So we are bifurcating the particular pradakshina kriyarhayam. How does that padam come about? Pradakshina and kriya and arha. There are three words. So first we are combining these two. Pradakshinasya kriya with the pradakshina kriya. Shashti tatpurushamasa. Now after that pradakshina kriyam ya arhati. So one who deserves the pradakshina kriya. So pradakshina kriyarha. So pradakshina kriyarha. Then saptami vibhakti kriyarharyam. So upapada samasa bhavati. Akaranta striling shabda saptami vibhakti ekvachana. But kriyarha, is it not a upapada? Arhati iti arha. I have written upapada samasa. Oh, okay. Upapada samasa. Akaranta striling shabda saptami vibhakti ekvachana. तस्याम तकारांत तद शब्दः स्त्री सप्तमी विभक्ति एकवचनम्. इदानीं त्वं दकारांत युष्मत् सर्वनाम शब्दः त्रिषु लिंगेषु समान प्रथमा एकवचनं साधु. अत्र अव्ययं मया लिखितम् अस्ति, परन्तु अत्र क्रियाविशेषत्वेन अस्य प्रयोगः अस्ति. न अव्ययम् आचरः. आंग इति उपसर्गः पूर्वं चर धातोः कर्तरि लंगि लंगलकारूपं मध्यम पुरुष एकवचनं परस्मैपदी रूपम्. सो आंग उपसर्ग अधिकं चर धातोः लंगलकारे मध्यम पुरुष एकवचन रूपं परस्मैपदी. So, when we say agacchati, the original upasarga is ang. So, by doing the ich sangya, we drop the ang, the panchama varna, ang, and we are using skevalam a iti, a plus char. You will get sometime a adhikam char, and actually it should be ang adhikam char. आंग इति उपसर्ग अस्ति. कर्तरि लंगी इत्युक्ते लंग लकारे मध्यम पुरुष एकवचन परस्मैपदी रूपम्. अस्तु, समयः अस्ति चेत् एकं श्लोकं कुर्मः वा? एतस्मिन् कोऽपि सन्देहः अस्ति वा? नास्ति महोदय. एकवारं तस्य पुनः श्लोकस्य पारायणं करोमि. धर्मलोपभयाद्राज्ञीं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः.
अग्रे वयं गमिष्यामः। अत्र इदानीं अज्ञानवश दिलीपेन दोषः कृतः इति वदति, परन्तु सा सुरभिः दिलीपाय शापं ददाति। अवजानासि मां यस्मादतस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रचेति त्वां सशापसा। अवजानासि मां यस्मादतस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रचेति त्वां सशापसा। एकवारम्। अवजानासि मां यस्मादतस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां सशापसा। हाँ, कोऽपि वक्तुमिच्छति वा? अनुवक्तुमिच्छति? हाँ, अहं भवानी वदामि। महोदय। हाँ, आदौ भवानी महोदय वदतु। अवजानासि मां यस्मात्तस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां सशापसा। यस्मादस्ते इति पुनः एकवारं वदतु। आम्, अवजानासि मां यस्मात्तस्ते, अहं यति कारणे न अत्र न भवति। अत्र पश्यतु, पदानि कानि सन्ति? यस्मात् अतः ते, यस्मात् अतः ते, यस्मादस्ते, यस्मात् अतस्ते इति वक्तव्यं। यस्मात् अतस्ते। पुनः वदामि, क्षम्यताम्। अवजानासि मां एतावत् पर्यन्तं करोतु। अवजानासि मां यस्मात्। टेल अप टू यस्मात्, देन दतस्ते न भविष्यति। यस्माददस्ते न भविष्यति, मां यस्माददस्ते न भविष्यति। अवजानासि मां यस्मादतस्ते न भविष्यति। अवजानासि मां यस्माददस्ते न भविष्यति। अग्रे। वदतु। मत्प्रसूतिमनाराध्य प्रजेति त्वां सशापसा। उत्तमम्। अन्य कोऽपि? अहं वदामि। विजया महोदय वदतु। अवजानासि मां यस्मात् ततस्तेन भविष्यति वदतु। प्रसूतिमनाराध्य प्रजेति त्वां शशापसा। उत्तमम्। कृष्णप्रिया भगिनी। आम् महोदय। अवजानासि मां यस्माददस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां शापसा। उत्तमम्। सत्यासी भगिनी। नमो नमः महोदय। अवजानासि मां यस्मादतस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां शशापसा। उत्तमम्। उत्तमम्। अहं वदामि महोदय। हाँ, सुब्बाराव महोदय। अवजानासि मां यस्मात् अतस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां सशापसा। उत्तमम्। मनोरमा भगिनी। अवजानासि मां यस्माददस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां शशापसा। उत्तमम्। अहं वदामि। हाँ, दक्षा भगिनी वदतु। अवजानासि मां यस्मात् अतस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां सशापसा। उत्तमम्। अन्य कोऽपि वक्तुमिच्छति? अहं वदामि महोदय। हाँ, लक्ष्मी वेम्पति महोदय वदतु।
किञ्चित् इन्तर्जाल समस्या वर्तते भगिनी, न श्रूयते। अन्य सर्वे म्यूट लक्ष्मी भगिनी, एकवारं वीडियो ऑफ करोतु, अनन्तरं वदतु। वीडियो ऑफ कृत्वा वदतु। न श्रोतुं शक्नुमः भगिनी। सा प्रवासं करोति इति मन्ये, अतः भगिनी वीडियो ऑफ करोतु, अनन्तरं वदतु। किञ्चित् बैंडविड्थ वर्धते। लक्ष्मी भगिनी, वेम्पति महोदय, प्रवासं करोति चेत् अन्म्यूट्, वीडियो ऑफ करोतु, अनन्तरं वदतु। गतवती वा? अस्तु अस्तु, वयम् अग्रे सरामः। अत्र कोऽपि तस्य पदच्छेदः? अहं करोमि महोदय। करोतु भगिनि। अवजानासि मां यस्मात् अतः ते न भविष्यति मत्प्रसूतिम् अनाराध्य प्रजा इति त्वां शशाप सा। उत्तमम्। इदानीं कृष्णप्रिया भगिनी, सन्धिविच्छेदम्। अजानासि अवजानासि मां यस्मात् ततस्ते यस्मात् तत्र जष्ट्वसन्धि आगच्छति। यस्मात् अनयोः पदविवरणं करोतु, अनन्तरं यस्मात् ददस्ते इति पदः सन्ति इति विद्यते। अवजानासि एतस्मिन् पदत्रयम् अस्ति। किं भवितुम् अर्हति अत्र? अवजानासि जानासि जानासि मां पर्यन्तं त्यजतु। केवलं यस्माद् यदस्ते एतदेव स्वीकरोतु, तस्मिन्नेव सन्धयः सन्ति। यस्मात् तत् तत्वा यस्मात् इजी अस्ति, चिन्ता मास्तु, सरलः अस्ति एव। सो जस्त्व कथं भवति, कुतः भवति, कुत्र भवति वदतु, चिन्तनं करोतु। यस्मात् तदनन्तरं ता दकारम् आगच्छति तत्र। तकारस्य दकारः आदेशः भवति, परन्तु केन कारणेन भवति? केन कारणेन यस्मात् what letter you have seen that made you think that it has been a just here? I am thinking yasmat adhikam tadaste. The will become yasmat na yasmat adhikam atah. यस्मात् अधिकम अतः। अतस्ते अतः अधिकम अतः अधिकम अस्ति वा अस्ति। भवती एव उक्तवती खलु, अतस्ते अतः अधिकम ते। का सन्धि? अधिकम अतः अधिकम ते। तर्हि सन्धि विषये इदानीं बोधयतु। दकार भविष्यति, जस्त्व सन्धि आगच्छति। यस्माद् अतः अधिकम अतः यस्माद् अतः इदानीं अतः अधिकम ते।
ते विसर्गस्य लोपं लोपः कुतः? सकारं सकारम् आगच्छति विसर्गस्य सकारादेशः सकारादेशः यदि अनेन अतस्ते इति रूपम्। यस्मात् अधिकम् अतः अधिकं ते, यस्मादतस्ते। अवगन्तुं शक्नोति वा? सर्वे अवगन्तुं शक्नुवन्ति खलु? यस्मादतस्ते न भविष्यति। इदानीम् अग्रे पृष्टप्रिया भगिनी। मत् प्रसूतिमनाराध्य प्रजेति त्वां शशाप सा मत्प्रसूतिम् अनाराध्य तत्र मत्प्रसूतिम् अनाराध्य पञ्चमः अनुस्वारसन्धि आगच्छति वा महोदय? अत्र अनुस्वार कुत्र विद्यते? नास्ति। अत्र पदच्छेदः मनोरमा भगिनिना कृता खलु? मत्प्रसूतिम् अनाराध्य। So matprasutim and anaradhya is a sanyoga. Then anaradhya, if you want to break anaradhya, an adhikam aradhya. An adhikam aradhya. Savarna dirgha sandhi asti. Ana adhikam aradhya, anaradhya. Idane prajeti. Prajaha iti, I think. प्रजाः किमर्थं विसर्गः? प्रजा केवलं प्रजा अधिकम् इव, प्रजा अधिकम् इति स्त्रीलिङ्गम् अस्ति। स्त्रीलिङ्गं प्रजा अकार आकार अस्ति, अनन्तरं कोऽपि एकवर्णः भवन्ति, इ उ ऋल् ऋ, अनेन गुणसन्धि आदेशः भवति। प्रजेति प्रजा अधिकम् इति प्रजेति। त्वां शशाप सा। So sandhi clear everyone, no doubt? Yes महोदय, धन्यवाद। अवजानासि मां यस्मादतस्तेन भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां शशापसा। So अत्र वसिष्ठः आदौ वदति, but he quotes, right? Now that Surabhi, as Surabhi is telling, avajanasi tvam maya anadaram kritam. Avajanasi mam yasmat mam anaj avajanasi tasmat te na bhavishyati. Kim na bhavishyati? Praja na bhavishyati. Kiyant praja na bhavishyati? यावत् पर्यन्तं मत् प्रसूतिम् अनाराध्य, यावत् पर्यन्तं मम सन्तितेः पूजां न करोषि तावत् पर्यन्तं ते प्रजा अपि न भविष्यति इति सा शशाप. So now Vasishtha is quotes and unquotes. Avajanasi mam yasma dataste na bhavishyati mat prasutim anaradhya prajeti. So praja. Then he unquotes. Then iti tvam sa shashapa. Now the Vasishtha telling. Iti tvam sa ityukte dhenu shashapa. So this shapa, the dhenu has told you, have given you, cursed you, that because you have not offered me the puja or pradakshina, and you have done the tiraskara of mine, because of that, you will not have a progeny till the time you offer the puja to my santati. So you will not have a santati also till the time you are doing a puja to my santati. This shapa was given by Surabhi to Dilipa.
अवगन्तुं शक्यते वा सर्वे? भवान् यस्मात् अतः ते यस्मात् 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 अतः ते हाँ जस्व संधि यस्मात् भवति। यस्मात् अधिकम् अतः हाँ, अनेन अनयोः मध्ये जष्ट्वं भवति। हाँ, अतः अधिकं ते विसर्गस्य सकारादेशः एंड विथ अतस्ते किमव न गन्तुं शक्नोति? न न अहं कुत्र तु शङ्का अस्ति? त इति प्रथम वर्ग यस्मात् पंचमी विभक्ति यस्मात् आमाम् अधिकम् अतः अवर्ण यानी स्वरः अस्ति। स्वरः हाँ। तर्हि भवेत् वा न भवेत्? पदस्य अन्ते यदा झल् वर्णाः सन्ति तस्य झलां झषो अन्ते अनेन सूत्रेण जष्ट्वम् आदेशो भवति। अच्छा, झलां झसो हाँ, सो जष्ट्व करने के लिए दो सूत्र हैं, झलां झषो अन्ते एंड झलां झष झषि। झलां झष। When झल वर्ण is followed by झष वर्ण, सॉरी झष वर्ण, तो जश आदेश होता है। जश इज द थर्ड वर्ण, जब गड़ द, सो थर्ड वर्ण of the वर्गीय व्यंजन। So there are two sutras combining this. So jhalam jasho ante and jhalam jas jashi. So jhalam jasho ante makes the sandhi here. Achha, because jhalam jas jashi will make this only when the what you say consonant third, fourth which are called karkasya mrudu vyanjana. Mrudi vyanjanaani santi. हाँ, so because here there is no mrudi vyanjanam, kevalam स्वरः अस्ति। अनयोः झलां झषो अन्ते। झलां झषो अन्ते, आमाम्। अस्तु, अग्रे सरामः। यस्मात् अधिकम् अतः जस्त्वम्, अतः अधिकं ते विसर्गस्य सकारादेशः, अतस्ते प्रजा अधिकम् इति गुणसन्धिः। मम सन्ततेः आराधनां विना भवतः सन्ततिः न भविष्यति इति सा सुरभिः कामधेनुः तुभ्यम् इति दिलीपाय शापं दत्तवती इति वसिष्ठः उक्तवान्। He narrates, Vasishtha is narrating that Surabhi has given you this shapah. मुनिः वसिष्ठः सन्ततेः अवरोधस्य कारणं कथयति। दिलीपः पूजार्हां कामधेनुं न पूजितवान्, अतः सा सुरभि तिरस्कृतः। सा कामधेनुः तं मम सन्ततेः पूजा सत्कारं विना तव सन्तत्युत्पत्तिः न भवेत् इति शापं दत्तवती। यावत्पर्यन्तं भवान् मम सन्ततेः सेवां न करिष्यति तावत्पर्यन्तं भवते सन्तति न भविष्यति इति। So this the curse was given by Surabhi, and that is the reason Dilipa in the second sarga is doing the seva of Nandini. We have all learned in the Kovida stara. And she cursed you thus, since you have shown disrespect to me, no progeny shall be born to you unless you propitiate my daughter. अन्वयार्थं पश्यामः। यस्मात् इत्युक्ते यस्मात् कारणात् मां कामधेनुम् अवजानासि तिरस्करोषि, अतः अस्मात् कारणात् मत्प्रसूतिं मम सन्ततिम् अनाराध्य असेवयित्वा यावत् न सेवयसि तावत् ते तव दिलीपस्य प्रजा सन्ततिः न भविष्यति न संपद्यते।
इति इत्थं सा कामधेनु त्वां दिलीपं सशाप, शापं दत्तवती। अस्तु, इदानीं वाक्यविश्लेषणं विभक्तिश्च पश्यामः। क्रियापदानि अवजानासि, भविष्यति, शशाप त्रीणि क्रियापदानि सन्ति। प्रथमा विभक्तौ सा प्रजा, द्वितीया मां त्वां मत्प्रसूतिं, पंचमी यस्मात्, षष्ठी ते, अव्ययम् अतः, अनाराध्य इति न। So we are doing khandanvaya and dandanvaya. I've told you there are two types of anvaya called dandanvaya and khandanvaya. So as there are three kriyapadam, so we will take each kriyapadam and doing the anvaya akanksha differently. So first we'll take avajanasi. So kaha avajanasi tvam, yasmat त्वं माम अवजानासि, यस्मात् त्वं माम तिरस्करोषि. So first you tell the reason, because you have not looked after me as I am supposed to, then she did the shapa, cursed, shashapa. So shashapa has two words. Then first shashapa is this, and bhavishyati, santati na bhavishyati iti. So we can take shashapa here, ataha. So because you have not done here, he told already, because you have not done this, ataha mat prasutim anaradhya te praja na bhavishyati iti sa tvam sashapa. So here the Vasishta is telling to Dilipa, and here Bhavishya and everything is telling is being quoted by Kamadhenu or Surabhi, quote unquote, as we say in English. Ataha mat prasutim anaradhya te praja na bhavishyati iti sa tvam sashapa. इति आकांक्षा क्रमः पश्यामः. शशाप, का शशाप, सा कामधेनुः, कं शशाप, त्वां दिलीपं सशाप, किमिति शशाप, न भविष्यति इति. का न भविष्यति, प्रजा, कस्य प्रजा, ते प्रजा, तव प्रजा, किम अकृत्वा, अनाराध्य, काम अनाराध्य, मत प्रसूतिम, किमर्थम सशाप, यस्मात् अवजानासि अतः, काम अवजानासि माम, पुनः कह अवजानासि त्वं. So we have done two different types of anvaya, once taking by shashapa and then gradually going back by taking one and another to kriyapadam. So anvayah katham bhavati, yasmat mam avajanasi atah mat prasutim anaradhya te praja na bhavishyati iti sa tvam shashapa. व्याकरणुषाः समासश्च पश्यामः. अवजानासि, अव इति उपसर्गेण सह ज्ञा धातोः कर्तरि लटि मध्यम पुरुष एक वचन रूपम परस्मैपदी. Lati, when I write lati, langi, loti, it means lat lakare. Ava iti upasargena saha nya dhatoho kartari lati rupam madhyam purush ek vachanam parasmaipadi. Mam dakaranta asmad sarvanam shabda dvitiya ek vachanam. Yasmat dakaranta yad sarvanam shabdah panchami ek vachanam. अतः अव्ययम ते तकारांत युष्मद् सर्वनाम शब्दः षष्ठी एक वचनम. न अव्ययम भविष्यति भू सत्तायाम इति धातोः कर्तरि लृटि प्रथम पुरुष एक वचनम परस्मैपदी रूपम लृट् लकारे. मत् प्रसूतिम, मम प्रसूतिः, मत् प्रसूतिः. ताम इति षष्ठी तत्पुरुषः. समास यदा अस्माभिः क्रियते
तत्र मत् आदेशः भवति, मत् त्वत् इति आदेशाः भवन्ति, तर्हि मत् आदेशः इति भवति, अतः मम प्रसूति मत् प्रसूति। ताम इति षष्ठी तत्पुरुष समासः, इकारान्त स्त्रीलिंग द्वितीय विभक्ति एकवचनम्। अनाराध्य न आराध्य नै तत्पुरुष समासः, अत्र न आराध्य न आराध्य एक्चुअली अ न भवति, अन अधिकम आंग अधिकम राध अधिकम ल्यप, दिस इज द टोटल उत्पत्ति ऑफ अनाराध्य। अन अन अधिकम आंग, आंग अने इज उपसर्ग, अन अधिकम आंग अधिकम राध इति धातुः ल्यप प्रत्यय। राध प्रजा आकारांत स्त्रीलिंग प्रथमा एकवचनम इति अव्ययम, त्वाम नकारांत युष्मद् सर्वनाम शब्दः द्वितीया एकवचनम, शशाप शपम आक्रोशे इति धातोः कर्तरी लिट् लकारे परस्मैपदी प्रथम पुरुष एकवचन रूपम। शशाप सप्तवती इति, सा दकारांत तद सर्वनाम शब्दः स्त्री प्रथमा एकवचनम्। महोदय, वदतु। अनाराध्य विग्रह वाक्यं न आराध्य एव भवति खलु? परंतु अत्र no, I changed it because na, if it's followed by a swara, it will become an, and if it is followed by vyanjana, it will stay as na. So if I say abrahmanah, so na brahmanah, so the vigraha vakyam will be na brahmanah, abrahmanah, because ba is a vyanjana, it is not a swara. Parantu अनुत्तिष्ठ यदा भवन्ति, न उत्तिष्ठ अनुत्तिष्ठ. That is a formation, but the vigraha vakyam itself will only be na aradhya, no? Okay, I'll write na aradhya only. I'm asking, I'm not saying that. No, it's okay. It is confusing. So I had written na aradhya only, but when that rupam will be instead of na, it will be added an. Yes, so that's when why it is I had a vowel, written. स्वरः अस्ति चेत् स्वरः अस्ति चेत् अन् भवति, व्यञ्जनः अस्ति चेत् न भवति। हाँ, विग्रहवाक्यं तु न आराध्य एव भवति। तथा एव अस्माभिः पठितम्। आमां, सम्यक्। तो अस्मिन् अन्य कोऽपि सन्देहः अस्ति वा? एकवारं श्लोकस्य पारायणं कृत्वा वर्गस्य समापनं कुर्मः। अवजानासि मां यस्मादतस्तेन भविष्यति, मत्प्रसूतिमनाराध्य प्रजेति त्वां सशापसा। अस्तु, यदि अद्य पाठिते यदि कोऽपि अंशे संशयः अस्ति चेत् प्रष्टव्यम्। कुत्रापि सन्देहः वर्तते चेत् पृच्छतु। नास्ति चेत् वर्गस्य समापनं कुर्मः। धन्यवादः महोदय।